सर्वा बाधा विनिर्मुक्तो धन धान्यात् कृतान्विता मनुष्यो मत्प्रसादेन भविष्यति न संशया स्वाहा। ॐ रोगानशेषान् पाहंसि तुष्टा रुष्टा तु कामान् सकलान् वेटा त्वस्तानां न विपन्नर्णां त्वस्ताः सहितां प्रियान्ति स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षे मामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षे मामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षे मामृतात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। मामा, ॐ मामा। भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। अब पितरों के नाम से आहुति डालेंगे, स्वधा बोलेंगे, स्वधा। ॐ सूक्ष्मशरीराय विद्महे प्राधानाय धीमहि मामा। तन्नो पितरः प्रचोदयात् स्वाहा। ॐ सूक्ष्मशरीराय विद्महे पुराधाताय धीमहि तन्नो पितरः प्रचोदयात् स्वधा। ॐ देवताभ्यः पितृभ्यश्च महायोगभ्य एव च नमः स्वाहाय सुधाय नित्यमेव नमो नमः स्वधा। ॐ सूक्ष्मशरीराय विद्महे पुराधाताय धीमहि तन्नो पितरः प्रचोदयात् स्वधा। ॐ रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः स्वाहा। ॐ रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः स्वाहा। ॐ मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये स्वाहा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः स्वाहा। ॐ हनु हनुमते नमः स्वाहा। ॐ हनु हनुमते नमः स्वाहा। ॐ वीरवीराय नमः स्वाहा। चलो, बस। सामग्री।